अथ 17 सर्गः। कृताभिषेको रामस्तु सीता सौमित्रिरेव च तस्माद् गोदावरीतीरात् ततो जग्मुस्वमाश्रमम्। आश्रमम् तमुपागम्य राघवः सह लक्ष्मणः कृत्वा पौर्वाह्निकम् कर्म पर्णशालामुपागमत्। उवास सुखितस्तत्र पूज्यमानो महर्षिभिः। स रामः पर्णशालायामासीनः सह सीतया विरराजमहाबाहुश्चित्रया चन्द्रमा इव। लक्ष्मणेन सह भ्रात्रा चकार विविधाः कथाः। तदासीनस्य रामस्य कथा संसक्तचेतसः। तम् देशम् राक्षसी काचिदाजगाम यदृच्छया। सा तु शूर्पणखा नाम दशग्रीवस्य रक्षसः। भगिनी राममासाद्य ददर्श त्रिदशोपमम्। दीप्तास्यम् च महाबाहुम् पद्मपत्रायते क्षणम्। गजविक्रान्तगमनम् जटामण्डलधारिणम्। सुकुमारम् महासत्त्वम् पार्थिवव्यञ्जनान्वितम्। राममिन्दीवरश्यामम् कन्दर्पसदृशप्रभम्। बभूवेन्द्रोपमम् दृष्ट्वा राक्षसी काममोहिता। सुमुखम् दुर्मुखी रामम् वृत्तमध्यम् महोदरी। विशालाक्षम् विरूपाक्षी सुकेशम् ताम्रमूर्धजा। प्रियरूपम् विरूपा सा सुस्वरम् भैरवस्वना। तरुणम् दारुणा वृद्धा दक्षिणम् वामभाषिणी। न्यायवृत्तम् सुदुर्वृत्ता प्रियमप्रियदर्शना। शरीरजसमाविष्टा राक्षसी राममब्रवीत्। जटीतापसवेषेण सभार्यः शरचापधृक्। आगतस्त्वमिमम् देशम् कथम् राक्षससेवितम्। किमागमनकृत्यम् ते तत्त्वमाख्यातुमर्हसि। एवमुक्तस्तु राक्षस्या शूर्पणख्या परन्तपः। ऋजुबुद्धितया सर्वमाख्यातुमुपचक्रमे। आसीद्दशरथो नाम राजा त्रिदशविक्रमः। तस्याहमग्रजः पुत्रो रामो नाम जनैः श्रुतः। भ्रातायम् लक्ष्मणो नाम यवीयान्मामनुव्रतः। इयम् भार्या च वैदेही मम सीतेति विश्रुता। नियोगात्तु नरेन्द्रस्य पितुर्मातुश्च यन्त्रितः। धर्मार्थम् धर्मकाङ्क्षी च वनम् वस्तुमिहागतः। त्वाम् तु वेदितुमिच्छामि कस्य त्वम् कासि कस्य वा। त्वम् हि तावन्मनोज्ञाङ्गी राक्षसी प्रतिभासि मे। इह वा किम् निमित्तम् त्वमागता ब्रूहि तत्त्वतः। सा ब्रवीद्वचनम् श्रुत्वा राक्षसी मदनार्दिता। श्रूयताम् राम तत्त्वार्थम् वक्ष्यामि वचनम् मम। अहम् शूर्पणखा नाम राक्षसी कामरूपिणी। अरण्यम् विचरामीदमेका सर्वभयङ्करा। रावणो नाम मे भ्राता यदि ते श्रोत्रमागतः। वीरो विश्रवसः पुत्रो यदि ते श्रोत्रमागतः। प्रवृद्धनिद्रश्च सदा कुम्भकर्णो महाबलः। विभीषणस्तु धर्मात्मा न तु राक्षसचेष्टितः। प्रख्यातवीर्यौ चरणे भ्रातरौ खरदूषणौ। तानहम् समतिक्रान्ता रामत्वा पूर्वदर्शनात्। समुपेतास्मि भावेन भर्तारम् पुरुषोत्तमम्। अहम् प्रभावसम्पन्ना स्वच्छन्दबलगामिनी। चिराय भव भर्ता मे सीतया किम् करिष्यसि। विकृता च विरूपा च न सेयम् सदृशी तव। अहमेवानुरूपा ते भार्यारूपेण पश्य माम्। इमाम् विरूपामसतीम् कराळाम् निर्नतोदरीम्। अनेन सह ते भ्रात्रा भक्षयिष्यामि मानुषीम्। ततः पर्वतशृङ्गाणि वनानि विविधानि च। पश्यन् सह मया कामी दण्डकान् विचरिष्यसि। इत्येवमुक्तः काकुत्स्थः प्रहस्य मदिरेक्षणाम्। इदम् वचनमारेभे वक्तुम् वाक्यविशारदः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 17 सर्गः।